ओम नमो भगवते वासुदेवाय। ओम श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षष्ठं विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम् अष्टमं स्कन्धम्। इन्द्रद्युम्नः पाण्ड्यकण्ठाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधैरालुलोके नैवागस्त्यं प्राप्तमात्युत्थ कामम् कुम्भोद्भूतिः संवृतः क्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वा तैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तदन्यम् दुग्धोऽम्बोधिर्मध्यभाजित्रिकूटे क्रीडन् चैले यूतपोयौ वशाभिः सर्वान् जन्तूनत्यवत्तिष्ठशक्त्यां त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्तेना दिव्यदेशत्व शक्त्या सोऽयं केदान प्रजानन् कदाचित् शैलप्रान्ते धर्मतान्तस्तरस्यां यूतैस्तादन् त्वत्प्रणुन्नोभिरेमे ऊहुस्तावद्देवलस्यापि स्थापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तितोऽसि स्वकानां तत्सेवाया वैभवाद् दुर्निरोधं युध्यन्तन्तौ वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्रसिद्ध्यै नैकाक्रान्तं हस्तिवर्यौ व्यधास्त्वम् आप्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैः समच्छन् पूर्वाभ्यस्तन् निर्विशेषात्मनिष्ठं स्तोत्रं चेष्टं स्तोन्वघाति परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं तमस्तं ब्रह्मेत्याशाद्यै नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् साक्ष्यारूढः प्रेक्षतो भूस्फुरस्ताद् हस्तीन्दन्तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे शाप्वे सहस्ती तत्स्वरूप्यं प्राप्यते दीप्यते स्म एतत् वृत्तं त्वाञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं जिष्णो विष्णु पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षट्विंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम् दुर्वासा सुखनीतराप्त दिव्यमाल्यं क्षत्राय स्वयमुपधाय तत्र भूयः नागेन्द्रप्रतिमृदिते शाशापशाकं काङ्क्षान्तिस्वितिधर देवदांश्च जानां शापेन प्रथित धरित द्विजरेन्द्रे देवेष्वप्यसुर जितेषु निष्प्रभेषु शर्वाधिकालजमेत सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्नां ते देवादितिज कुलौ विधाय सन्धिं पीयूषं परिमततेति पर्यशास्वं तन्दानं कृतवति दानवै सुरौघे मन्तानन्नयति मदेन मन्तराद्रिं विष्टेऽस्मिन् बदरमिवोह वोद्वहन्
खगेन्द्रे सद्य त्वं विनिहितवान् पयः पयोधौ आदाय द्रुतमत वासितिवरत्रां पादोदौ विनिहित सर्वबीजजाले पारब्धे मतन विदौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोसुरारीम् शुद्धाद्रौ शुभित जलोदरे ददानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यतितप्तमेषु तत्प्रियैषी प्राणीषि कमटतनुं कठोरपृष्ठां व्रज्यातिस्तर कर्परेण विष्णु विस्तारात् परिगतलक्ष्ययोजनेन अम्बोधः कुहर गतेन वश्मना त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेत उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मत्ते निर्म निर्मेतु धृत निह सम्मदेन सर्वे आविश्य द्वितीय गणेऽपि तत्पराजे वैवश्यं परिशमयन् नवीवृतस्तान् उद्दाम भ्रमण जवून् न मद्गिरीन्द्र न्यस्तैकस्थिरतर हस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिषादयः प्रभो प्रमोदात् उद्भ्रान्ता नुनु गुरुपात पुष्पवर्षाः दैत्यौघे भुजग मुखानिलेन तप्ते तेनैवैत्रित शकुलेऽपि किञ्च दात्ते कारुण्या तव किल देव वारिवाहाः तावर्षन्मरगणान् दैत्यसङ्घान् उद्भ्राम्यद्बहुतिनि नक्रचक्रबाले तत्राब्धौ चिरमतिथेऽपि निर्विकारे एकस्त्वङ्करयुग पृष्ठसर्पराजः सम्राजन् पवनपुरेश पाहि योगात् इति श्रीमन्नारायणे क्षीराब्धिमतने कूर्मावतारवर्णनम् नाम सप्तविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ अष्टाविंशतितमं दशकम् अमृततेन कालकूटात्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवर्णनम् अमृतोत्पत्तिवर्णनं च करलं तरलानलं पुरस्ताजलधेरुद्विजकालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निप औ भवत्प्रियार्थम् विमतत्सु सुरासुरेषु जाता सुरभिस्तामृषशुन् न्यदास्तिदामन् अयरत्नमभूतये भरत्नम् युतरुरुष्टाप्सरसः पुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य या विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि तत्तहृदे तदैव देव्ये हृदशेन्द्रो मणिपीठिका व्यतारी सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिभिर्भिरयुप्य सिञ्चन् अभिषेकजलानुपातिमुग्धत्वदपङ्कैरवभूषिताङ्गवल्ली मणिकुण्डलपीतचेलहार प्रमुखैस्ताममदादयोन्वभूषन् वरणरज मातभृङ्गनादां ददती सा कुश कुम्भमन्दयाना पदसिञ्चितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद ईर्षद्रुहिनाद सर्वदेवान् गुणभोजाप्य विमुक्त दोषलेशान्
अवमृश्य सदैव सर्वरम्ये निहिता त्वयि यापि दिव्यमालां पुरसा तरसा ममानितैनां भुवनानां जननीमनन्य भावां बधुरो दीक्षणश्री परिभृष्ट्या परिपुष्टता विश्वम् अतिमोहन विभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्व मेनाम् अति सम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरि रुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमतेन कालकूटात् युक्तिवर्णनन् लक्ष्मी स्वयं वर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टविंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। अथ श्रीमन्नारायणीयम् एकोनत्रिंशत्तमं दशकं देवानाममृतोपलब्धिप्रकारवर्णनम् उद्गच्छ तस्तव कराब्जमृतं हरत्सु दैत्येषु तान् शरणानुनीय देवान् तद्यशिरोदरितदेव भवत्प्रभावात् उद्यस्वयूस्त्य कलहादिज बभूवः श्यामां रुचापि वयसापि तनुं ददानीं प्राप्तोऽसि तुङ्गुच मण्डलभङ्गु त्वं पीयूषकुम्भकलहौ परिमुच्य सर्वे कृष्णाकुलाः प्रतीययुत्वदु रोजगुम्बे का त्वं मृगाक्षि विभजस्व सुधामि मामित्यारूढरागविवशान् प्रियता च तोमून् विश्वस्य ते मयि कतौ कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधा कलशमेषु तदत्सु सात्वं दुश्चेष्टितं मम सहध्वमिधिब्रुवाणां पङ्क्तिप्रभेदविनिश्लेषिततेव दैत्यः लीला विलासगति विस्तमदास्सुदान् त्वाम् अस्मास्मियं प्रणयि नीत्यसुरेषु तेषु जोषं स्तुतेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवशतो निजरूपमेत्य स्वर्भानुमद्दपरिता सुदौर्यलाभीः त्वत्तत्सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरै खलु ते व्यगृह्णन् घोरे तद्मूर्च्छतिरणे बलिदैत्यमायाव्यामोहिते सुरगणे त्वमिहा विरासीः त्वं कालनेमि मत मालिबुकान् जगन्त शक्रो जगान बलिजम्बवलान् तपाकान् शुष्काद्र दुष्करवदे नमुचो नलूने हेनेन नारदिघरान्य ऋणोदनं योषा वपुस्तनुज मोहन माहितन्ते श्रुत्वा विलोकन कुतूहलवान् महेशः वैदसमं गिरिजया च गतः पदन्ते स्तुत्वाम्ब्रवीद विमितं त्वमतो निरोधाहम् आरामसी मणिच कंदुक घातलीला लोलायमान नयनां कमनी मनोज्ञां त्वामेष वीक्ष विगलद्वसनां मनोभू वेगादनंग
त्रिपुराङ्गसमालि लिङ्गं भूयोऽपि विद्रुतवती पदाब्जदेवः वीर्यप्रमोक्षविकसत् परमात्त बोधः त्वन्मानितस्तव महध्वज त्वमुवाच देव्य तत्तादृशस्त्वमव वातनिकेतनाथम् इति श्रीमन्नारायणीये देवानाममुतो फलभिप्रकारवर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरु भगवन्नमस्ते, नारायणाखिल गुरु भगवन्नमस्ते। अथ श्रीमन्नारायणीयं वामनावतारवर्णनं त्रिंशत्तमं दशकम्। चक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनु क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीननुसुरान् त्रिलोकीं चक्रे वशेष तव चक्रमुखादभीतः पुत्रातिदर्शनवशा ददिर्विषण्णा संकाश्यपन् निजपतिं शरणं प्रपन्ना तत्पूजनं त्वदुदितं हि पयोव्रताख्यं साधादशाहमचरत्वयि भक्तिपूर्णा तस्यावदौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुस्वयमाविरासीः नम्रान् च तामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः तं काश्यपे तपसि सन्निध तत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधातां प्रासूत च प्रकट वैष्णवदिव्यरूपं साद्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याशमं तमभिवर्षति पुष्पवर्षैः हर्षकुले सुरकुले कतकृत सूर्यघोषे पद्वाञ्जलिं जय जयेति नुतः पृथिव्यां पन्तक्षणे पटुतमौ वटुरूपमादाः तावत् प्रजापतिमुखैरुपनीय मौञ्जी दण्डाजिनाक्षवलयादिभिः रक्ष्यमाणः देदीप्यमानवपुरीशकृताग्निकार्यः सम्प्रास्थिता बलिगृहं पृथताश्वमेधं कात्रेण भाविमहिमोचित गौरवं प्राग् व्यावृण्वतेन धरणीं चलयन्नयासीः तत्रं परोष्मतिरणा विवाददानः दण्डं च दान भजनेष्विव सन्निधातुं तानर्बदोत्तरतटे अयमेधशालां ते आसेदुषित्वयि रुचाकव रुद्धनेत्रैः भास्वन् क्रिमेश दहनोऽनु सनत्कुमारः योगीनुकोऽयमिति शुप्रमुखश्च शङ्के आनीतमाशु भृगुभिर्महसापि भूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत सुकृती परिनिज्य पादौ तत्काय मन्वदधृते मूर्धनि कीर्ततीतं प्रह्लादवंशज तया क्रतुभिर्द्विजेषु विश्वासतो नु दधिनन्दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं तत्त्वौ विभो कुरु पुरालय पालयेताः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम त्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्द नमस्ते, नारायणाखिल गुरो भगवन् नमस्ते। अथ श्रीमन्नारायणीयं बलिदत्तहरण वर्णनं नाम एकत्रिंशत्तमं दशकम्। प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वतापि त्वामाराध्यन्न जितरचयन् नञ्जलिं सञ्जगात
मत्तः किन्ते समभिलषितौ विप्रसूना वदत्वं वित्तं भक्तं भवनमवनि वाक्पि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपकर्णकारुण्यपूर्णो यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामास्ति तत्त्वं सर्वं देहि इतु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशन्मां त्रिभगमिहति याचसे बालिशस्त्वं सर्वां भूमिवृणु किममुनीत् यालपद्वां सतृप्यन् यस्मादर्पात् त्रिपदपरिपूर्त्य क्षमः क्षेपवादां बन्धन् च सावगम तद दर्भोऽपि गाढोपशान्ति पादत्रय्या यदि न मुदितो विष्टपैनापि तुष्यत् युक्तेऽस्मिन् वरद भवत दातु कामे तदायतोऽयं दैत्याचार्यस्तव खलु परीक्षात्मिनः प्रेरणार्थं मामादेयं हरिरयति मतिं रक्तमेवा बभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्द्यावल्या निजदयितया तत्तपादात्य तुभ्यं चित्रं चित्रं सकलमपि सप्रापयत्तोऽप्य पूर्वं निस्सन्देहं दितिकुलपथौ त्वय्यशेषार्पणं तत् व्यातन्वाणी मुमुक्षुर्ऋषयः सामराः पुष्पवर्षम् दिव्यं रूपं दव च तदितं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृदधवधि कृत्य विश्वाण्डभाण्डं त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो रसिचत पुनाद्योज्ज्वलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुनृते ते चरात् रुत्सवेस्मिन् बेरिनिघ्नन् भवनमचरज्वाल ज्वाम्बवान् भक्तिशाली तावद्दैत्यस्तनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो यद्वशात् प्राग्जितास्मः दिवो युद्धैरिति बलिगिरा केतपातालमापुः पाशैर्बद्धं पदकपतिना दैत्यमुच्चैरवादैः तार्तीकन्दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मोद्रिणि प्रणय भगविन् नित्यकम्पौ वदन्तं प्रह्लादस्त्वं स्वयमुपगतो मानयन्नस्तवी त्वां तत्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते स्तुत्रि दिवि विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरत् यन्वगृह्णा बलिन्तें विप्रैस्तन्तान्वितमखवर पाहि वातालयेशम् इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम 31तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ श्रीमन्नारायणीयं 32तमं दशकं मत्सावतारवर्णनम्। पुरा हयग्रीवमहासुरेण षष्ठान्तराद्योत्यद काण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधिस्थः किल मत्स्यरूपं सत्यव्रतस्य द्रमिला
भर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ स्वञ्ज्वलिताकृतिस्त्वम् अदृश्यता कश्चन बालमीनः क्षिप्तञ्जलो त्वां चकितौ विलोक्य निन्ये पात्रेण मुनिस्वगेहम् कल्पैरहोबि कलिशीं च कूपं वाप्यं सरश्चानशिषे विभो त्वं योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदि दृक्षुमेणं सप्ताहमास्वेति वदन् यासीः प्राप्ते त्वदुक्ते अनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सादमः पारवारिन् युद्घूर्णमानः शरणय्ययौ त्वां धरान् त्वदादेशकारीम वाप्तां नौरूपिणी मारुरु पुस्तदाते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविर भूर्महीयान् जशाकृति योजन लक्षदीर्घां तदानुमुच्चैस्तरतेजसं त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरिणीं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संतूयमानर्वरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्थं वैवस्वताख्यं मुनिमादधानः क्रोधाद्धरा दयग्रीवम विद्युतो भूः त्वतुङ्गशिङ्के शतवक्षसन्तं निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये पीतहृदे ददानः नागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम त्रिंशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अष्टमं स्कन्दं समाप्तम्